अथ नारायणोपनिषत्। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधेतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम। अथ पुरुषो ह वै नारायणो कामयत प्रजाः सृजेयेते नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणे नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसे नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते। ओम अथ नित्यो नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदकं सर्वं यद्भूतं यच्च भव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यात शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् यगेवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्यक्षेकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येते अनपब्रवः सर्वमायुरेते विन्दते प्राजापत्यकं रायुस्पोषं गौपत्यो ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति यगेवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकदा समपरत्तदेतदोमिते यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात्। ओम नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यते तदिदं परं पुण्डरीकं विज्ञानगणो तस्मात्तिदावन्मात्रो ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणो कारणरूपमकार परब्रह्म एतदथर्वशीर्षो योधीते प्रातरधियानो रात्रिकृतं पापं नाशयते सायमधियानो दिवसकृतं पापं नाशयते माध्यं दिनमादित्याभिमुखो धियान पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति यगेवं वेद इत्युपनिषत्। ओम शान्तिः शान्तिः शान्तिः।